ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयाणव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवा तोका जतनया जशय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावा दुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणाणोऽस्माकं भोज्यविता तनूनां पृतनाजितगुं सामानमुग्रमग्निगुं हुवेम परमास्तकस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाश्च होता नव्यस्तजसि स्वाञ्चा आग्ने तनुपं विप्रयस्मास्मभ्यं च सौभगमाजजस्व गोभिर्जुष्टमयुजो निषिक्तं तपेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकह्यमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।